विवसतां सन्निदधते मधु क्षीरा द्राक्षा मधुरि मधुरीना पणितरामः शिशिरधरणे शीतकिरणः स्मरो हंसक्षेत्रः तरनु च परामारहरयः हमीरुल्लेखाभिः शिशुभिरवसानेषु घटितः भजन्ते वर्णास्ते तव जननि नामावयवताम् स्वयं योनिं लक्ष्मीं हृदयमिदमादौ तव मनो निधायैते नित्ये निरवधि महाभोगरसिका भजन्ते त्वां चिन्तामणि गुणनिबद्धाक्षवलया शिवग्नौ ध्रुवन्तः सुरविकृतताराहुतिशतैः शरीरं त्वं शम्भो शशिमिहिरवक्षोरुहयुगम् तवाज्ञानं मन्ये भगवति नवात्मानमनघम् अतः शेषशेषी त्ययमुपै